सर्वेभ्यो नमः। आधुनिक संस्कृत साहित्यमधिकृत्य अनुसन्धानस्य शोधकार्यस्य वा संभावना इति विषयमवलम्ब्य संक्षेपेण किञ्चित् विवेचनं करोमि। महानयं विषयः वर्तते। आधुनिक संस्कृत साहित्य भाण्डागारः निरुपमः, सुतरां नितरां च विशालः वर्तते। अत्यन्तं समृद्धोऽपि वर्तते। नानाविधाः नवीनाः प्रवृत्तयः तत्र विकासम् आपेदिरे। शोधस्य नाना दिशः तत्र सम्भवन्ति। दिङ्मात्र निर्देशनम् अहं करिष्यामि। प्रथमं तावत् आधुनिक संस्कृत साहित्य विषयक शोध कार्याय ग्रंथसूची संदर्भ सूची निर्मेया। शोध कार्याय यह विषय चितः तत्कृते संदर्भ ग्रंथाः मूल ग्रंथाः सहायक ग्रंथाः के सन्ति तेषां प्रामाणिकी सूची निर्मेया। सूची निर्माणाय बहवः ग्रंथाः सन्ति। मम संपादने आधुनिक संस्कृत साहित्य संदर्भ सूची इति पुस्तकं प्रकाशितम्। अहं संपादकः सहायकत्वेन रमाकान्त पाण्डेय धीरेन्द्र कुमारः इति द्वौ संपादकौ मम तत्र स्तः। संपादकत्रयं तत्र वर्तते। प्रथमं संस्करणं द्व्युत्तर-द्विसहस्रतमे वर्षे प्रकाशितं राष्ट्रीय संस्कृत संस्थानात्। तदानीं मानित संस्कृत विश्वविद्यालयः आसीत् राष्ट्रीय संस्कृत संस्थानं। तस्मात् विश्वविद्यालयात् पुस्तकमिदं प्रकाशितम्। अत्र एकोत्तर-द्विसहस्रतमं वर्षं यावन्ति पुस्तकानि दृष्टिगोचराणि जातानि आधुनिक संस्कृत साहित्यस्य तेषां पुस्तकानां सूची अत्र वर्तते। अत्र 98-द्विसहस्र पुस्तकानि सूचितानि सन्ति। 98-द्विसहस्रं प्रविष्टयः अत्र सन्ति। 6-अष्टादशसहस्रतमं वर्षं यावत् 6-अष्टादशशतं वर्षं यावत् 1860 तः आरभ्य एकोत्तर-द्विसहस्रतमं वर्षं यावत् पुस्तकालयेषु आधुनिक संस्कृत साहित्यस्य ये मौलिकग्रन्थाः, रचनात्मकग्रन्थाः, काव्यानि, महाकाव्यानि, खण्डकाव्यानि, नाटकानि वा प्रकाशितां गतानि दृष्टिगोचराणि जातानि तेषां सूची इयं निर्मिता। पुस्तकानि तु इतोपि दशगुणं स्युः। इयं केवलं संख्या यावन्ति पुस्तकानि पुस्तकालयेषु दृष्टानि तावतामेव पुस्तकानां सूची वर्तते। बहूनि पुस्तकानि पुस्तकालयेषु न सन्ति, प्रकाशितानि किन्तु पुस्तकालयेषु न सन्ति। सर्वे पुस्तकालयाः न दृष्टाः। पुण्यपत्तन विश्वविद्यालयस्य प्रगत संस्कृताध्ययन केन्द्रस्य पुस्तकालयः, सागर विश्वविद्यालयस्य पुस्तकालयः अत्यन्तमेव समृद्धः पुस्तकालयः वर्तते आधुनिक संस्कृत साहित्य दृष्ट्या। एवमेव च अन्ये केचन पुस्तकालयाः दृष्टाः। समग्रेऽपि भारते तथा सर्वेक्षणं नैव कृतम्। अतएव इयं सूची परिपूर्णा नास्ति। इतोपि दशगुणं स्युः पुस्तकानि इति। दशगुणितानि पुस्तकानि स्युः, किन्तु 2,000-अधिकं पुस्तकानाम् अत्र सूची निर्मिता वर्तते। द्वितीयं संस्करणम् एतस्यैव आधुनिक संस्कृत साहित्य संदर्भ सूच्याः 11-द्विसहस्रतमे वर्षे राष्ट्रीय संस्कृत संस्थानादेव प्रकाशितम्। संपादकाः ते एव सन्ति। अहमस्मि, आचार्यवर्यः रमाकान्त पाण्डेयः, आचार्यः धर्मेन्द्र कुमार सिंहदेवश्च इति त्रयाणामपि सम्पादने ग्रन्थमिदं प्रकाशितम्। पुनरपि द्वितीयं संस्करणं समागतम्।
अत्र 40,000 प्रविष्टयः सन्ति। तेषु तासु षष्ट्युत्तर 300 प्रविष्टयः मुख्ये भागे सन्ति। 80,000 प्रविष्टयः परिशिष्टे सन्ति। अत्रापि दिग्दर्शनमात्रमेव केवलं मन्तव्यम्। यावन्ति पुस्तकानि अत्र सूचितानि ततोपि 10 पुस्तकानि न्यूनान्यूनं स्युः प्रकाशितानि विगतेषु 20 वर्षेषु। अतः ये शोधार्थिनः सन्ति तेषाम् अयं प्रयासः स्यात् यत् यानि पुस्तकानि अत्र न सूचितानि तानि यदि क्वचित् दृश्येरन् तर्हि तैः अत्र योज्यानि। इदं तु एतादृशः प्रकल्पः भवेत् यत् विकसमानं निरन्तरम् अत्र वृद्धिर्भवेत्। अत्रापि 11,द्विसहस्रतमं वर्षं यावत् यावन्ति पुस्तकानि दृष्टानि तान्येव सूचितानि। तदनन्तरं यावन्ति पुस्तकानि एकविंशशतकम् अस्मिन् वर्षे एकविंशशतके प्रकाशितानि। 24,द्विसहस्रतमं वर्षं यावत् क्रिस्ताब्दं यावत् यानि यानि पुस्तकानि प्रकाशितानि तेषामपि संकलनं करणीयं। सूची इयम् अद्यतनी भवेत् इति प्रयासः करणीयः। एतादृशः प्रयासः प्रवीण पंड्या वर्येण क्वचित् कृतः, एस् रङ्गनाथ महोदयेनापि कृतः। एतादृश्यः अन्याः सूचयः अपि अत्र योजनीयाः इति ग्रन्थसूची निर्माणाय उपादेया सामग्री एताभ्यः सूचीभ्यः आदातुं शक्यते। स्वयमपि पुस्तकालयेषु सर्वेक्षणं विधाय ग्रन्थानां सूची निर्मेया। बहवः तादृशाः ग्रन्थाः सन्ति येषु आधुनिकसंस्कृतसाहित्ये विषये पुष्कला चर्चा वर्तते। हिस्ट्री ऑफ क्लासिकल संस्कृत लिटरेचर एवं कृष्णमाचार्य महोदयस्य वर्तते। तेन बहूनाम् आधुनिक संस्कृत साहित्यकाराणां परिचयः अस्मिन् ग्रन्थे प्रदत्तः वर्तते। मदीयः ग्रन्थः वर्तते आधुनिक संस्कृत साहित्य का समग्र इतिहास इति हिंदी भाषायां। तत्र प्रायशः 50,800 पृष्ठेषु ऊनविंश शतके विंश शतके च एकविंश शतकेऽपि ये ये ग्रन्थकाराः प्रामुख्येन दृश्यन्ते तेषां परिचयः प्रदत्तः वर्तते। एकविंशत्युत्तरद्विसहस्रतमं वर्षं यावत् ये ये कवयः महाकवयः नाट्यकाराः शास्त्रकाराः निबन्धकाराः गद्यकाराः वा दृष्टाः तेषां ग्रन्थानां यथाशक्यम् अत्र परिचयः तेषां ग्रन्थकाराणां च परिचयः अत्र अस्मिन् ग्रन्थे प्रदत्तः वर्तते। 21वीं शताब्दी का संस्कृत साहित्य इति अयं ग्रन्थः प्रवीण पंड्या वर्यस्य संपादने प्रकाशितः वर्तते। ममापि नाम तत्र प्रधान संपादकत्वेन योजितः वर्तते। प्रयासः अत्र पंड्या वर्यस्य वर्तते। अयमपि ग्रन्थः अत्यन्तमेव उपादेयः वर्तते। एतादृशाः अन्येपि ग्रन्थाः सन्ति तेभ्यः सामग्री संकलनं कर्तुं शक्यते। मया या सूची निर्मिता वर्तते रमाकान्त पाण्डे धर्मेन्द्र कुमारयोः सहयोगेन द्वितीयं संस्करणं यस्याः प्रकाशितं तत्र 11,द्विसहस्रतमं वर्षं यावत् यावन्ति पुस्तकानि आधुनिकसंस्कृतसाहित्यस्य प्रकाशितानि दृष्टिपथं गतानि तानि तत्र सूचितानि सन्ति। तेषु षडुत्तर-300 महाकाव्यानि सन्ति। 63,700 रूपकाणि सन्ति। 67,500 खण्डकाव्यानि सन्ति। 20,100 मुक्तककाव्यसङ्ग्रहाः सन्ति। 50,300 विविधकाव्यानि सन्ति। 13,100 उपन्यासाः सन्ति। 37,300 कथानिकाः सन्ति। 27,200 अनूदितग्रन्थाः सन्ति। 23 केवलं बालसाहित्यग्रन्थाः सन्ति। 17,400 शास्त्रीयाः ग्रन्थाः सन्ति। वैज्ञानिकसाहित्यग्रन्थाः सन्ति।
इति एतावान् विस्तारः आधुनिकसंस्कृतसाहित्यस्य वर्तते। एतदपि केवलं हिमखण्डस्य उपरितनं केवलं कोणं यद् दृश्यते तस्यैव निदर्शनम् अत्र कृतं। टिप ऑफ आइसबर्ग इत्यस्यैव निदर्शनम् अत्र एतेन जायते। महान् विस्तारः वस्तुतः वर्तते। यतोहि महाकाव्यानि इतोपि अत्यन्तम् अधिकतरं सन्त्येव, किन्तु 86% महाकाव्यानाम् अत्र सूचना गृहीता। बहुभिः पंडितैः महाकविभिः स्वप्रयासेन स्वकीयाः ग्रन्थाः प्रकाशिताः। तेषां प्रचारः तथा न जातः, पुस्तकालयेषु ते न सन्ति, किन्तु प्रयासेन प्राप्तुं शक्यन्ते। अतः एव एतादृशानां ग्रन्थानां सप्रयासं पुनरुद्धारः करणीयः। सूची च इयं पुनरपि अद्यतनत्वं प्रापणीया। किन्तु एतेनापि ज्ञातुं शक्यते यत् कियत् साहित्यं, कियत् विपुलं साहित्यं संस्कृते आधुनिककाले अस्मिन् अस्माकं साम्प्रतिके काले विरच्यते। नवीनाः प्रवृत्तयः दृष्टिगोचराः जायन्ते अस्मिन् काले। तत्र प्रामुख्येन याः प्रवृत्तयः सन्ति नवीनाः, तासां सूचना अत्र गृहीता वर्तते। यथार्थवादः रियलिसम् इति कुत्रचित् विजृम्भते। समाजस्य यथा यथं चित्रणं करणीयं प्राचीनकाव्येष्वपि वर्तते, किन्तु इदानीं मध्यमवर्गसमाजस्य चित्रणं, निम्नवर्गसमाजस्य चित्रणं क्वचित् क्वचित् साहित्ये यथा यथार्थदृष्ट्या क्रियते। इयं प्रवृत्तिः नवीना क्वचित् विजृम्भते, आविष्क्रियते वा नूतनैः रचनाकारैः। आधुनिकतावादः अस्य लक्षणं करणीयं। को नाम आधुनिकतावादः, मॉडर्निज्म किं वर्तते, को नाम आधुनिकतावाद इति पदार्थः, किन्तु विमर्शः कर्तुं शक्यते। अस्तित्ववादः एक्सिस्टेन्शियलिज्म, संस्कृते अस्य का आवश्यकता इति वक्तुं शक्यते, ते वदन्तु नाम। किन्तु ये महान्तः कवयः सन्ति संस्कृतस्य इदानीन्तनाः, तेषां काव्येषु अयं वादः क्वचित् क्वचित् प्रतिफलति। केशवचन्द्रदासः महान् उपन्यासकारः वर्तते। हर्षदेव माधवः सुकविः वर्तते। सार्थक प्रतिपादितस्य अस्तित्ववादस्य क्वचित् क्वचित् लक्षणं तेषां रचनासु प्रतिफलति। उत्तराधुनिकतावादः इयं नवीना प्रवृत्तिर्वर्तते, पोस्ट मॉडर्निज्म। तत्र बह्व्यः नवीनाः परम्पराः, परिधिषु याः परम्पराः आसन्, ट्रेडिशन्स् ऑन पेरिफेरी, तासां परम्पराणां तत्र संग्रहणं भवति। परिदृश्यं किञ्चित् नवीनं जातम् इति इयमपि प्रवृत्तिः आधुनिके संस्कृतसाहित्ये वर्तते। व्यक्तिवादः, इंडिविजुअलिज्म बहुषु काव्येषु वर्तते। प्राचीने काव्ये तथा व्यक्तिवादः नास्ति। इदानीं तु वैयक्तिकी वेदना, कवयितुः स्वकीयैव वेदना, आत्मनिष्ठता इति कवितासु इदानीम् अभिव्यक्तिं नीयते। प्राचीनकाव्ये वस्तुनिष्ठता वर्तते। इदमपि पथपरिवर्तनं, प्रस्थानपरिवर्तनं च जातम्। बह्व्यः नवीनाः अन्याः प्रवृत्तयः दृष्टिगोचराः भवन्ति। गान्धीवादस्य प्रभावः, पुष्कलः प्रभावः, महान् प्रभावः वर्तते। ये महान्तः कवयः सन्ति आधुनिककालस्य, तेषु गान्धिनः सर्वातिशायि व्यक्तित्वं तेषां रचनासु सङ्क्रान्तं वर्तते। नवीनाः विधाः बह्व्यः विकसिताः आधुनिके संस्कृतसाहित्ये। प्राचीनसाहित्ये तथा इमाः विधाः न सन्ति। कथानिका, शॉर्ट स्टोरी, उपन्यासः, नावेल्, यद्यपि प्राचीना या कथा वर्तते, बाणभट्टस्य कादम्बरी या वर्तते, तस्यामपि उपन्यासस्य लक्षणं किञ्चित् विनियुज्येत। किन्तु आधुनिका या उपन्यासः वर्तते, तस्य सामग्र्ये साकल्येन लक्षणं प्राचीनकथासु तथा न चरितार्थतां याति। उपन्यासविधा
नवीनैव विधा वर्तते, आधुनिककालस्य विधा वर्तते। बहवः उपन्यासाः समकालिके संस्कृतसाहित्ये विरचिताः। इयं नवीना विधा वर्तते, एकाङ्करूपकं वर्तते, रेडियो रूपकं वर्तते, ललितनिबन्धः फाइन् एसे वर्तते, गजल काव्यं वर्तते, विलाप काव्यम्, इलेजी इति कस्यचित् स्वजनस्य निधनानन्तरं वैयक्तिकी वेदना कवेर्यथा अभिव्यक्तिं गच्छति, तां वेदनां प्रकटयन् कविः कवितां लिखति। उर्दू भाषायां मर्सिया, आङ्ग्लसाहित्ये इलेजी, संस्कृते च विलापकाव्यं, शोककाव्यं वा इति नवीना विधा। बहूनि अत्यन्तं मार्मिकानि काव्यानि आधुनिककाले विलापकाव्यविधायां विरचितानि सन्ति। प्राचीनसाहित्ये कस्यचित् स्वजनस्य निधनानन्तरं कश्चन नायकः विलापं करोति, अजविलाप, प्रतिविलापादि प्रसङ्गाः सन्ति, किन्तु स्वतन्त्ररूपेण यथार्थदृष्ट्या अयं स्वजनः मम आसीत्, तस्य निधनानन्तरम् अहं वेदनाविह्वलः कवयामि, श्लोकाः परिस्फुटन्ति मम मानसात् इति कृत्वा या रचना विधीयते सा अन्यैव विधा वर्तते। बहूनि परशतं विलापकाव्यानि संस्कृते लिखितानि सन्ति। अश्रुविसर्जनं यादवेश्वर तर्क रत्नस्य अत्यन्तं मार्मिकं काव्यं वर्तते। प्रायशः 300 श्लोकाः तत्र सन्ति। संसारस्य विश्वसाहित्यस्य दीर्घतमा इलेजी, दीर्घतमं विलापकाव्यमिदं स्यात् इति अहं मन्ये। हाइकु, ताङ्का, शिजो इति वैदेशिककाव्यविधाः सन्ति। हर्षदेव माधवः एतासु विधासु पुष्कलं कवयति। यात्रावृत्तान्तः, यात्रावृत्तं वा ट्रेवलाग् इति नवीना विधा वर्तते। विचित्रपरिषद यात्रा इति क्षमादेव्याः, क्षमादेवी राव महोदयायाः अत्यन्तमेव रमणीयं वर्तते यात्रावृत्तान्तं। पुरस्तात् पारिस् इत्यपि गोपबन्धु मिश्रस्य पेरिस् यात्रायाः वर्णनम् अत्यन्तं प्राञ्जलगद्ये सरसवर्णनं पेरिस् प्रवासस्य तेन कृतम्। तत् यात्रावृत्तविधायाः उज्ज्वलं निदर्शनं विचित्रपरिषद यात्रादि ग्रन्थेषु प्राप्यते। वैज्ञानिकं साहित्यं वर्तते। एवमेव सोनेट् विधा वर्तते। तस्याः कृते क्वचित् स्वनितं, क्वचित् सुनीतं, क्वचित् कलापिका, क्वचित् स्तवकम् इत्यादीनि नामानि दीयन्ते। इयं नवीना विधा वर्तते। बहुभिः कविभिः सोनेट् काव्यानि संस्कृते प्रणीतानि सन्ति। बालसाहित्यं, पृथक् रूपेण बालसाहित्यं बालानां कृते संस्कृते प्राचीनकाले तथा न विरचितं। पञ्चतन्त्रादयः ग्रन्थाः सन्ति, किन्तु शिशूनां, बालकानां मनोविज्ञानम् अवगत्य तेषां कृते स्वतन्त्ररूपेणैव साहित्यं लेखनीयम् इति प्रवृत्तिर्वर्तते। इयं नवीना विधा वर्तते। जीवनचरितं, बायोग्राफी, शङ्करजीवनाख्यानं, स्वपितुः जीवनाख्यानं क्षमादेव्या प्रणीतं, तदत्र निदर्शनं वर्तते। आत्मकथा, ऑटोबायोग्राफी, आत्माराम भंडारकर काशीस्थः पंडितः आसीत्। अत्यन्तमेव स्पृहणीयं, प्रशंसनीयं साहित्यं तस्य वर्तते। तेन विद्यार्थी इति नाम्ना आत्मकथा लिखिता। अन्याः अपि आत्मकथाः संस्कृते आधुनिककाले लिखिताः सन्ति। तपोवनस्वामिनः ईश्वरदर्शनम् अथवा तपोवनचरितम् अत्यन्तमेव परिष्कृतसंस्कृते भव्यम् उदात्तमोत्तमं निदर्शनं प्रस्तौति कवित्वस्यापि। गद्ये पद्ये च समं कवयति तपोवनस्वामी। असौ चिन्मय मिशन संस्थापकस्य चिन्मयस्वामिनः गुरुः आसीत् तपोवनस्वामी। किन्तु संस्कृतं यथा लिखति, प्रौढसंस्कृतस्य अत्यन्तं भव्यम् उदात्तम् उज्ज्वलं रूपं तस्य रचनायां वर्तते। संवेदनशीलता, कल्पना, यात्रा, हिमालय यात्रा यथा तेन वर्णिता वर्तते। स्वजीवनस्य अत्यन्तमेव मार्मिकाः अनुभवाः, आध्यात्मिकी यात्रा, आध्यात्मिकाः अनुभवाः
तेन यथा वर्णिताः तेन इदं यत् काव्यं वर्तते न केवलम् आत्मकथायाः अत्यन्तं रमणीयं निदर्शनं समग्रेऽपि संस्कृतसाहित्ये अलङ्कारभूतमिदं काव्यं वर्तते। एवमेव कोरदरामचन्द्रकवेः आत्मकथा वर्तते। सोदय काव्यं वर्तते तस्य मधुसूदनमिश्रेण राष्ट्रीयसंस्कृतसंस्थाने सहायक कुलसचिव पदे अयं कार्यं करोति स्म मधुसूदनमिश्रः। तस्य आत्मकथा वर्तते काव्यरूपेण लिखिता श्वेतम् इति आत्मकथा तस्य वर्तते। पत्रसाहित्यं नवीना विधा वर्तते। पत्रकाव्यानि लिखितानि सन्ति, विडम्बनकाव्यानि, पेरोडी, सिटायर इति जग्गू शिंगरायस्य सम्मार्जनी स्तुतिः रमणीयं काव्यं वर्तते। तत् नवीना भावना वर्तते। झाडू सम्मार्जनी इति सम्मार्जन्या स्तुतिं करोति कविः। लण्डन चरितं वर्तते नरोत्तम शास्त्री गांगेयस्य, तदपि विडम्बन काव्यं वर्तते, व्यङ्ग्यकाव्यं वर्तते। संस्मरणं मेमोयर्स इति विधा वर्तते, रेखाचित्रं पेन पिक्चर स्वल्पमेव स्वल्पानि उदाहरणानि सन्ति। रेखाचित्राणि तथा न इदानीन्तनैः साहित्यकारैः लिखितानि, संस्मरणानि क्वचित् क्वचित् दृश्यन्ते। एवमेव लोककाव्यानि बहूनि सन्ति, कजली कजरी इत्यादीनि। इत्थं भव्यः नवीना विधा आधुनिके संस्कृतसाहित्ये विकसन्ति। तासु साहित्यं वर्तते। स्वस्य अनुसन्धानाय एतासु नवीनविधासु यद्यत् साहित्यं वर्तते तद्विषये यदि यत्र अनुसन्धानं न जातं तद्विषये अनुसन्धानं करणीयम् इति अनुसन्धानदिक् एका भवितुमर्हति। पुरातनविधासु नावीन्यं कथम् आगतम् इति अयमपि शोधविषयः भवितुमर्हति। यथा महाकाव्यस्य मानदण्डः परिवर्तितः, तत्र नायकः तथा न भवति। इदानीं मध्यमवर्गस्य कश्चन संघर्षशीलः जनः महाकाव्यस्य नायकः भवितुमर्हति। समग्रः समाजः, समग्रं राष्ट्रं महाकाव्यं भवितुमर्हति, नायकः भवितुमर्हति। यथा जनविजय महाकाव्यं वर्तते परमानन्दशास्त्रिणः, तत्र समग्रं राष्ट्रमेव नायकम्। आपातकालः इंदिरा गांधी वर्यया यः आरोपितः तं कालमधिकृत्य वर्णनं कृतं समग्रे महाकाव्ये अत्यन्तं मार्मिकं महाकाव्यं वर्तते। यादृशी यातना जनतया अनुभूता आपातकाले तस्य विस्तरशा वर्णनं कृतं। तत्र कश्चन एकः नायकः न वर्तते, समाजः नायकः, जनता नायकी कृता वर्तते। तत्र संस्कार संगरम गणेश गंगाराम पेंडारकर कृतं महाकाव्यं वर्तते। तत्र मध्यम वर्गीय समाजस्य चित्रणं कृतं। गंगापुत्रावदानं निरंजन मिश्रस्य महाकाव्यं वर्तते। तत्र हरिहर स्वामिनः येन गंगायाः पर्यावरण रक्षायै गंगायाः शुद्धये आंदोलनं कृतं, आत्मनः देहः विसर्जितः, तस्य महाकाव्ये अत्र जीवनचरितं निरूपितम्। अन्यदपि महाकाव्यं तत्र निरञ्जनमिश्रस्य वर्तते, तत्र मध्यमवर्गीयसमाजस्य चित्रणं कृतम्। अद्यापि इति अत्यन्तमेव विलक्षणं काव्यं वर्तते वासुदेवशास्त्रिणः सार्वभौमस्य। तत्र भव्यविधाः अन्तर्गुम्फिताः, तत्र संस्मरणानि सन्ति, यात्रावृत्तान्ताः सन्ति, निबन्धाः सन्ति, किन्तु एकसूत्रात्मकता वर्तते, तत्र एकात्मकता वर्तते इति महावाक्यायमानं समग्रम् एतत् पुस्तकं वर्तते। स्वकीयजीवनस्य 80 वर्षानन्तरं स्वकीयजीवनस्य यात्रामयम् आलिखति, तस्याः विवरणं प्रददाति। संस्कृतम् अत्यन्तमेव सरलं सहजं निर्झरवत् प्रवहति, गद्ये तथैव पद्ये। एतादृशं विलक्षणं काव्यमिदम् अद्यापि इति वर्तते। लहरी इति पुरातनी विधा वर्तते, किन्तु अत्र नवीनः भावबोधः इदानीन्तने काले यानि यानि लहरी काव्यानि विरचितानि तेषु संक्रान्तः वर्तते। यथा गलगली रामाचार्येण गांधी महात्मा यदा दक्षिणाफ्रिका देशात् परावृत्तः, तदनन्तरं स्वदेशे तेन यत् कार्यम् आरब्धं तदधिकृत्य पञ्चलहरी काव्यानि तेन प्रणीतानि। महाकविः वर्तते गलगली रामाचार्यः, अत्यन्तमेव
प्रतिभा संपन्न कवि वर्तते विंश शतकस्य स्वदेशीय लहरी गांधी टोपी लहरी श्रीचक्र लहरी बहिष्कार लहरी बाइकाट इति विषयमधिकृत्य बहिष्कार लहरी कारागृह लहरी श्रीचक्र लहरी इति तु चरखा इति पदार्थमवलम्ब्य लहरी काव्यं प्रणीतम् किन्तु काव्यं रमणीयं वर्तते सर्वत्र उत्तमं काव्यं वर्तते पञ्चस्वपि लहरी काव्येषु अयं महाकविः वर्तते विषयः नवीनः प्रवृत्तिः नवीना राष्ट्रम् अत्र प्रतिबिम्बतां गतं राष्ट्रस्य स्वातन्त्र्यसङ्घर्षः प्रतिबिम्बतां गतं गान्धिनश्चरित्रं रमणीयतया उज्ज्वलतया उदात्ततया अत्र निरूपितं रागकाव्यं पुरातनी विधा वर्तते जयदेवस्य गीतगोविन्दकाव्यं रागकाव्यं वर्तते अभिनवगुप्तेन रागकाव्यलक्षणं कृतं कोहलेन वस्तुतः लक्षणं कृतं रागकाव्यस्य यत् काव्यं नैकेषु रागेषु गीयते गीतानि तत्र नाना रागेषु गीयन्ते तत् काव्यं रागकाव्यं भवति उपरूपकम् एतत् वर्तते रागकाव्यं वस्तुतः श्रव्यकाव्यं नास्ति दृश्यकाव्येषु परिगणितं रागकाव्यं गीतगोविन्दं दृश्यकाव्यं वर्तते तत्र नृत्यं क्रियते इति कृत्वा दृश्यकाव्यं तत्रापि गीतानि विविधैः रागैः गीयन्ते इति कृत्वा रागकाव्यं रागकाव्यं पुरातनी विधा आधुनिकैः कविभिः रागकाव्यानि लिखितानि किन्तु तत्र भावभूमिः नवीना वर्तते मदीयं गीतधीवरं वर्तते तत्र धीवरं नौकाचालकम् आश्रित्य गीतानि प्रणीतानि तत्र समुद्रः प्रतीकः नौका प्रतीकभूता वर्तते कायः प्रतीकभूतः धीवरः प्रतीकभूतः समग्राणि गीतानि तदधिकृत्य लिखितानि तस्य सङ्घर्षमधिकृत्य प्रणीतानि इति चेतना तत्र नवीना अन्यान्यपि रागकाव्यानि स्वातन्त्र्यसङ्घर्षनिरूपकानि रागकाव्यानि हरिदत्तपालिवालेन रामनाथपाठकप्रणयिना तत्र लिखितानि सन्ति स्वतंत्रता संग्राम में संस्कृत का योगदान इति मम ग्रंथः वर्तते तत्र एतेषां रागकाव्यानां स्वतंत्रता संग्रामम् अधिकृत्य यत् साहित्यं लिखितं संस्कृते तस्य च विस्तरशः मया परिचयः दत्तः सोऽपि ग्रन्थः अवलोकनीयः नूतनानाम् आभाणकानां प्रयोगः आधुनिके संस्कृतसाहित्ये कथं भवति नूतनाः आभाणकाः आविष्क्रियन्ते परस्सहस्रम् आभाणकाः नवीनाः परिकल्पिताः स्युः आधुनिकैः साहित्यकारैः तेषाम् अन्वेषणं करणीयम् केवलं द्वित्राणि उदाहरणानि दातुं मया शक्यन्ते केरलवर्मा महान् साहित्यकारः वर्तते अयं मलयाळं भाषायाः पिता आधुनिक मलयाळं साहित्यस्य पिता कथ्यते फादर ऑफ मॉडर्न मलयाळं लिटरेचर तथैव संस्कृते अपि महत् साहित्यम् एतेन प्रणीतं वर्तते विशाख विजय महाकाव्यम् अस्य अत्यन्तमेव प्रौढं संस्कृत महाकाव्य संस्कृत महाकाव्य साहित्ये सर्वश्रेष्ठ महाकाव्येषु परिगणनार्हं वर्तते एतस्य महाकाव्यं मुक्तक काव्यानि बहूनि अनेन प्रणीतानि तस्मिन्नेव विशाख विजय महाकाव्ये नायकस्य चरित्रं तु उज्ज्वलं वर्तते किन्तु नायकस्य भ्राता वर्तते सः शासकः जातः सः अत्यन्तमेव अत्याचारपरायणः वर्तते दुराचारः वर्तते विलासी वर्तते तद्विषये तेन लिखितं कोऽपि न प्रक्रियायाम् अविरत धृत कौतूहलं कोऽपि न प्रक्रियायामेव अविरत कौतूहलं तेन ध्रियते स्म इति तत्र वर्णनं कृतम् अत्र सर्वथा नवीनः आभाणकः वर्तते कोऽपि न प्रक्रिया इति का प्रक्रिया इति अवगन्तव्यम् नूतनशब्दानां निर्माणं परस्सहस्रं नूतनाः शब्दाः आधुनिके साहित्ये निर्मिताः सन्ति कोशग्रन्थाः अपि नवीनाः केचन निर्मिताः सन्ति ते अवलोकनीयाः किन्तु ये आधुनिकसाहित्यकाराः सन्ति तैः नवीनाः शब्दाः बहुशः निर्मिताः स्वयं परिकल्पिताः निर्मिताः सन्ति वैदेशिकानां नाम्नां तत्र संस्कृतीकरणं कृतम् इत्यपि प्रवृत्तिर्वर्तते शिवराजविजयः वर्तते अंबिकादत्तव्यासस्य तत्र मुअज्जम इति चरित्रं वर्तते तस्य कृते मायाजिह्वः मुअज्जमस्य कृते मायाजिह्वः रोशन आरा इति राजकुमारी वर्तते तस्याः कृते रसनारी इति पदम् इति नाम प्रयुक्तं नवीनानि छन्दांसि बहूनि आविष्कृतानि
तेषां किञ्चित् निदर्शनं प्रागपि कृतं। सोनेट् नवीन नवीनं छन्दः वर्तते। इतरभाषा छन्दसां प्रयोगः कृतः। ब्रजभाषा छन्दसाम् आधुनिकैः कविभिः प्रयोगः क्रियते। दोहा, सोरठा, चौपाई इति तु प्राचीन साहित्येपि वर्तते। पज्झटिका छन्दः वर्तते। किन्तु कुण्डलिया, छप्पय इति बहुषु छन्दस्सु आधुनिकैः साहित्यैः तेलुगु भाषायाः छन्दांस्यपि उपात्तानि आन्ध्रप्रदेशीयैः संस्कृतरचनाकारैः इति इतरभाषा छन्दसां मनोहारी प्रयोगः तैः कृतः। तेन नावीन्यं किञ्चित् आगतम्। नवीनाः रीतयः क्वचित् क्वचित् प्रयुज्यन्ते, आपाद्यन्ते आधुनिके साहित्ये। तत्र चेतना प्रवाहशैली, स्ट्रीम ऑफ कॉन्शियसनेस, वर्जीनिया वुल्फ उपन्यासप्रणेत्री वर्तते। आङ्ग्लभाषायाः प्रसिद्धा रचनाकर्त्री वर्तते। यूलिसिस् वर्तते उपन्यासः जेम्स् जॉयस् महोदयस्य। एतादृशेषु साहित्यकारेषु वैदेशिकेषु इयं शैली विजृम्भते। तत्र चेतनायाः प्रवाहः कथं शब्देषु प्रतिफलति, वाक्येषु प्रतिफलति इति रीतिः तत्र परिवर्त्यते। तदनुसारेण केशवचन्द्रदासस्य उपन्यासेषु इयं शैली प्रयुक्ता। विसङ्गतनाट्यशैली, एब्सर्ड् थियेटर्, यथा बर्तोल् ब्रेख्त् महोदयस्य वेटिंग फॉर गोदो इति नाटकं वर्तते। इयम् आधुनिकजीवनस्य अनुभवः, विखण्डितजीवनस्य अनुभवस्तु वर्तते। तस्य विभक्तिः क्रियते, नाट्येषु क्रियते इति केषाञ्चित् नाट्यकाराणां। सिद्धेश्वर चट्टोपाध्यायस्य नाटकेषु क्वचित् हर्षदेव माधवस्यापि कल्पवृक्षमधिकृत्य तस्य नाटकेषु इयं नाट्यशैली विजृम्भते। वैदेशिकसाहित्यस्य प्रभावः क्वचित् क्वचित् वर्तते। केषुचित् कविषु विशिष्य वर्तते। प्रकाश पाण्डेयः कविः वर्तते। तेन आङ्ग्लभाषायाः साहित्यं भृशमधीतम्। आङ्ग्लकवीनां प्रभावः तस्य रचनासु दरीदृश्यते। उपेक्षिताः महान्तः ग्रन्थकाराः महाकवयः सन्ति, ते अनुसन्धेयाः। केरल वर्मा यस्य नाम मया गृहीतं, तस्य विपुलं साहित्यं वर्तते। सर्वतनुसन्धानं तस्य साहित्यमधिकृत्य न जातं। बहवः ग्रन्थाः तस्य अध्येतव्याः, अन्वेष्टव्याः, अनुसन्धेयाः सन्ति। राजराज वर्मा आङ्ग्लसाम्राज्यं महाकाव्यं तस्य प्रणीतं वर्तते। महाकाव्यमपि पुनरुद्धरणीयम्। यतोहि समग्रं महाकाव्यं देवनागर्यां नैव प्रकाशितं, मलयाळं लिप्यां प्रकाशितं, किन्तु अत्यन्तं प्रौढं महाकाव्यं वर्तते। इदमपि महाकाव्यं संस्कृतसाहित्यस्य सर्वश्रेष्ठ महाकाव्येषु परिगणनार्हम्। यतोहि कथम् आङ्ग्लैः पादप्रसारः कृतः, अत्र कथं स्वकीयं शासनम् अत्र स्थापितम् इति समग्रः इतिहासः अत्र महाकाव्ये वर्णितः वर्तते। परिष्कृता शैली वर्तते, प्रौढी वर्तते उपन्यास महाकाव्ये। अस्मिन् काव्यकण्ठ गणपतिमुनिः अत्यन्तं प्रचुरं साहित्यं तस्य वर्तते, अन्वेष्टव्यम्। बेलमकोण्ड रामराय कविः दार्शनिकः वर्तते। प्रौढाः शास्त्रग्रन्थाः तस्य सन्ति, काव्यग्रन्थाः अपि सन्ति। हमीरचंद्र शास्त्री देहली स्थे लाल बहादुर शास्त्री विद्यापीठे इदानीं भवतां यः राष्ट्रीय विश्वविद्यालयः वर्तते, तत्रैव आचार्यः आसीत्। तस्य विपुलं साहित्यं वर्तते। रामनाथ तर्करत्न ऊनविंश शतकस्य अत्यन्तं श्रेष्ठः साहित्यकारः वर्तते। तस्य आर्या लहरी, वासुदेव विजयं महाकाव्यम् इति एतादृशाः ग्रन्थाः सन्ति। किन्तु कविः अद्भुतः कविः वर्तते। आधुनिकसमाजस्य प्रवृत्तीनां चित्रणं यथा करोति, आर्या छन्दस्सु प्रामाणिकतया करोति, तद् भव्यं काव्यं, उदात्तं काव्यं तस्य रचनासु परिस्फुरति। गलगली रामाचार्यस्य मया उल्लेखः कृतः। बद्रीनाथ झा श्रेष्ठः कविः आसीत्। ऊनविंश शतके प्रादुर्भूतः, विंश शतके राधामधिकृत्य महाकाव्यं तस्य वर्तते। अन्यानि बहूनि मुक्तककाव्यानि तस्य सन्ति। भुवनेश्वरकरः साधु कवयति, अयमपि उपेक्षितः कविः वर्तते। महाप्रज्ञः मुनिः नथमलः
विपुलं साहित्यं तस्य वर्तते। महाकाव्यानि सन्ति, खण्डकाव्यानि सन्ति, शास्त्रीयग्रन्थाः सन्ति। हरिदत्तपालिवालनिर्भयः प्रचुरं साहित्यम् अनेन प्रणीतं, किन्तु कालकवलितं। क्वचित् यदि प्रयासेन पुनरुद्धारः कर्तुं शक्यते तर्हि प्रयासः करणीयः। यतोहि अस्य साहित्यं रावणायनं महाकाव्यम् एतेन प्रणीतं। रावणं नायकीकृत्य महाकाव्यं प्रणीतं। स्वतन्त्रता संग्रामम् अधिकृत्य नैकानि गीतानि अनेन प्रणीतानि, अत्यन्तं ओजस्वी गीतानि अनेन प्रणीतानि। क्वचित् क्वचित् उद्धृतानि दृश्यन्ते। तदानीन्तने काले संकलनानि तेषां गीतानां प्रकाशितानि, किन्तु अस्य सर्वाणि पुस्तकानि नष्टानि, प्रायशः न लभ्यन्ते। क्वचित् यदि लभ्येरन् तर्हि अस्य महतः कवेः पुनराविष्कारः कर्तुं शक्यते। महाराजेन पाण्डेयः गजलकाव्येषु निपुणः वर्तते। अस्यापि ग्रन्थाः केचन प्रकाशिताः सन्ति, किन्तु तथा न चर्चिताः। एतादृशानां कवीनां साहित्यमधिकृत्य अनुसन्धानम् अपेक्षते सम्प्रति। क्षेत्रविशेषस्य साहित्यम् अनुसन्धानपथं नेयम्। यद्यपि अनुसन्धानकार्याणि तादृशानि जातानि। मध्यप्रदेशस्य संस्कृतसाहित्यं, मध्यप्रदेशानां संस्कृतसाहित्ये अवदानम् इति विषयम् अधिकृत्य शोधकार्यं जातम्। उत्कलप्रदेशस्य संस्कृतसाहित्यम् अधिकृत्य शोधकार्यं जातम्। किन्तु तथापि बहूनि तादृशानि उपेक्षितानि सन्ति क्षेत्राणि, स्थलविशेषाणि, यत्र साहित्यं प्रचुरं प्रणीतं पण्डितैः, तदुपेक्षितम्। एकम् उदाहरणं मया दीयते। मिथिलाञ्चले मधुबनी क्षेत्रे सरिसवपाही इति ग्रामः वर्तते। तत्र सहस्राब्दी पर्यन्तं संस्कृतसाहित्यस्य परम्परा विकासं प्रपेतिरे। महान्तः नैयायिकाः, महान्तः पण्डिताः, कवयश्च तस्मिन् ग्रामे प्रादुरभवन्। किशोरनाथ झा महोदयेन सरिसवपाही इति ग्रामे यत् संस्कृतसाहित्यं विकासं प्राप, तदधिकृत्य मैथिलभाषायां पुस्तकमेकं सम्पादितं। किन्तु अस्य ग्रामस्य यत् साहित्यं वर्तते तत् तथा प्रचारं नैव प्रपेतिरे। गङ्गानाथ झा अत्रैव जनिं प्राप। बहवः महान्तः पण्डिताः अत्र जनिं लेभिरे। विदेशेषु संस्कृतसाहित्यस्य संवर्धनं जातं, तदपि प्रायशः चर्चितं तथा न भवति। कार्ल केप्लर जर्मन भाषायाः पण्डितः वर्तते, संस्कृतविद् वर्तते। तेन यवनशतकं सुभाषितशतकम् इति काव्यद्वयं प्रणीतम्। नेपालदेशे महान्तः कवयः, महान्तः पण्डिताः सन्ति, तैः प्रचुरं साहित्यं प्रणीतं संस्कृते। एवमेव सिंहलदेशे आधुनिककालेऽपि साहित्यं लिख्यते। दक्षिणपूर्वेशिया देशेषु किञ्चित् साहित्यं विरच्यते। विदेशेषु अमेरिकादेशे, अन्येषु देशेषु ये प्रवासी भारतीयाः सन्ति, संस्कृतज्ञाः सन्ति, ते कवयन्ति। बाङ्ग्लादेशे संस्कृतस्य रचनाकाराः सन्ति। यदा अहं संस्कृतप्रतिभा इति त्रैमासिकसंस्कृतपत्रिकायाः सम्पादकः अभवं, 5 वर्षेषु मया सा पत्रिका प्रकाशिता। साहित्यकादम्याः पत्रिका सा वर्तते। तदा मया तत्र एकः स्तम्भः एव निवेशितः, अन्ताराष्ट्रियसंस्कृतसाहित्यमधिकृत्य। तत्र अमेरिकादेशीयानां संस्कृतकवीनां, प्रवासी संस्कृतकवीनां रचनाः प्रकाशिताः। बाङ्ग्लादेशस्य संस्कृतपण्डितानां कथाः तत्र प्रकाशिताः। एवमेव रूसदेशीयः अनस्तासिया गुरिया इति पण्डिता वर्तते। तेन रूस भाषाया, रशियन् भाषाया साहित्यात् अनुवादाः संस्कृते कृताः। तेषु केचन अनुवादाः मया तस्याः प्रकाशिताः इति। एतादृशाः प्रयासाः पुनरपि करणीयाः। विदेशेषु यत् संस्कृतसाहित्यं प्रणीयते तद्विषयेऽपि अस्माभिः अन्वेषणम्, अनुसन्धानं च करणीयम् इति एका दिक् भवितुमर्हति। सम्प्रदायविशेषसम्बद्धं साहित्यम्, अत्र नानादिशः सन्ति। चैतन्यसम्प्रदायमधिकृत्य चैतन्यमतानुयायिनां संस्कृतपण्डितानां, संस्कृतकवीनां प्रचुरं साहित्यं वर्तते आधुनिकेऽपि काले। मेन्स् ब्रू इति तु वैदेशिकः पण्डितः वर्तते, सः चैतन्यमतानुयायी वर्तते। राधाष्टकम् इति रमणीयं काव्यं तस्य वर्तते, प्रकाशितं
सोपज्ञ टीकया सहितं प्रकाशितं संस्कृते कवयति श्लोकं साधु गुम्फति एवमेव क्रिश्चियन धर्म अधिकृत्य बहु साहित्यं संस्कृते वर्तते। क्रिस्तु भागवतम् इति पीसी देवस्य महोदयस्य महाकाव्यं वर्तते। कबीर पंथम् अधिकृत्य साहित्यं वर्तते। साधु पंथम् अधिकृत्य प्रचुरं साहित्यं वर्तते। बसव पंथ बसवेश्वरस्य यः संप्रदायः वर्तते तदनुयायिनां साहित्यं संस्कृते वर्तते। एवमेव ये सन्ता अभवन् तत्तत् सच्चरितम् अधिकृत्य काव्यानि संस्कृते सन्ति। यथा कर्णीचरितामृतम् कर्णी मात्रम् अधिकृत्य महाकाव्यम् अनेन प्रणीतम्। एतादृशानां सतां महापुरुषाणां नवीनानां जीवनचरितं क्वचित् क्वचित् प्राप्यते। तेषां धर्मसम्प्रदायः वर्तते तदधिकृत्य तत्र चर्चा क्रियते। एतदपि अनुसन्धानविषयः अयमपि अनुसन्धानविषयः भवितुमर्हति। विस्मृतनायकानां विषये फॉरगॉटन हीरोज ये सन्ति तान् अधिकृत्य साहित्यं संस्कृते वर्तते। तत् साहित्यमपि क्वचित् उपेक्षितं भवति। शिवकुमारशास्त्रिणः वीरकुमारसिंहचरितं वर्तते। कुमारसिंहः स्वतन्त्रता संग्राम सेनानी अभवत्। राजा आसीत् मिथिला प्रदेशे अत्यन्तमेव वीरः महाप्रतापशीलः आसीत्। 80 वर्षं यावत् 80 वर्षायुर्यावत् आङ्ग्लशासनेन असौ युयुधे। तस्य चरितमधिकृत्य वीरकुमारसिंहचरितं महाकाव्यं शिवकुमारशास्त्रिणा प्रणीतम्। तीन्द्रजीवनचरितं भास्करस्वामिनम् अधिकृत्य गंगाधरशास्त्रिणां काव्यं वर्तते। एतादृशानि बहूनि काव्यानि सन्ति। तानि अन्विष्यते विषये अनुसन्धानम् अन्वेषणं च करणीयं शोधकार्यं च करणीयम्। एका अपराधिक भवितुमर्हति। त्रिभाषिका वा रचनाकाराः सन्ति। तेषाम् एकस्यां भाषायां यत् साहित्यं वर्तते स्वकीयभाषायां मातृभाषायां संस्कृते च तेषां यत् साहित्यं वर्तते उभयोः तारतम्यिकः विशेषः कः इति अत्यन्तमेव सूक्ष्मतया अवलोकनीयम्। अयं तु वस्तुतः सूक्ष्मावबोधस्य विषयः वर्तते। नागार्जुनः महाकविः वर्तते। मैथिलभाषायाः महाकविः वर्तते। संस्कृतस्य अत्यन्तम् उज्ज्वलः कविः वर्तते। तेजस्वी कविः वर्तते। हिंदी भाषायाः कविरपि वर्तते। किन्तु संस्कृते यथा लिखति तादृशः विशेषः संस्कृतकाव्येषु यः विशेषः तस्य वर्तते स तस्य हिंदी काव्ये न वर्तते। हिंदी कवितायां तस्य ये विशेषाः सन्ति ते तस्य संस्कृतकवितासु न सन्ति। मैथिलकाव्ये तस्य ये विशेषाः सन्ति ते तस्य संस्कृतकाव्ये हिंदी काव्येषु हिंदी रचनासु वा न सन्ति। अयं भारतीयसाहित्यस्य महान् रचनाकारः वर्तते। केचन रचनाकाराः एकस्यामेव भाषायां न प्रगल्भाः सन्ति पटवः सन्ति नाना भाषासु लिखन्ति। बहवः एतादृशाः रचनाकाराः सन्ति। एकस्यैव कवेः विविधभाषासु रचनाकर्मणि यत् तारतम्यं तद् गवेषणाविषयः भवितुमर्हति। अयं तु गम्भीरः विषयः वर्तते। सूक्ष्मदृशा गम्भीरानुसन्धानपुरस्सरम् अत्र शैली विषयशैली प्रवृत्तिः अभिनिवेशः कथं भाषाभेदेन भेदं याति इति अन्वेषणं करणीयम्। अत्रैव विरमामि। केचन विषयाः मया गृहीताः। दिग्मात्रनिदर्शनं मया कृतम्। आधुनिकसंस्कृतसाहित्ये नवीनाः अनुसन्धानदिशाः या भवितुमर्हन्ति स्वयमपि स्वकीयानुशीलनेन स्वकीयाध्ययनेन नवीनाः दिशाः अवगन्तव्याः आविष्करणीयाः। अत्रैव विरमामि। सर्वेभ्यो धन्यवादाः। नमो नमः।